శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగి హృద్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం. నేడు క్షీరాబ్ది ద్వాదశిని పురస్కరించుకుని ఆ శ్రీమన్నారాయణునికి ప్రీతిపాత్రమైన విష్ణు సహస్రనామ స్తోత్రాన్ని పఠించేందుకు వేదికపై సిద్ధంగా ఉన్నారు గాయత్రి బృందం. ఈ సాయం సంధ్యావేళ ఆ శ్రీమన్నారాయణుని స్మరిస్తూ మీరందరూ కూడా విష్ణు సహస్రనామ స్తోత్ర పారాయణ చేయవలసిందిగా కోరుతున్నాం. పారాయణను ప్రారంభించవలసిందిగా మనవి. హరి ఓం. ఓం విశ్వస్మై నమః. విశ్వం విష్ణుర్వషట్కారో భూతభవ్యభవత్ప్రభుః భూతకృద్భూతభృద్భావో భూతాత్మా భూతభావనః భూతాత్మా పరమాత్మా చ ముక్తానాం పరమాగతిః. అవ్యయః పురుషः సాక్షి క్షేత్రజ్ఞోక్షర ఏవ చ. యోగో యోగవిదాన్నేతా ప్రధానపురుషేశ్వరः నారసింహవపుః శ్రీమాన్ కేశవः పురుషోత్తమः. సర్వశర్వశివస్థాణుర్భూతాదిర్నిధిరవ్యయः సంభవో భావనో ప్రభవః ప్రభురీశ్వరः. శంభురాదిత్యః పుష్కరాక్షో మహాస్వరः. అనాదినిధనో ధాతా విధాతా ధాతురుత్తమः. అప్రమేయో ఋషికేశః పద్మనాభో మరప్రభుః. విశ్వకర్మా మహాస్వస్థా సవిశ్వస్తవిరో ధ్రువః. అగ్రాహ్య శాశ్వతః కృష్ణో లోహితాక్షో ప్రతద్ధరః. ప్రభూతశ్రీకగుప్తామ పవిత్రం మంగళం పరం. ఈశాన ప్రాణద ప్రాణో జ్యేష్ఠ ప్రజాపతిః. హిరణ్యగర్భో భూగర్భో మాధవో మధుసూదనః. ఈశ్వరో విక్రమీ ధన్వీ మేధావీ విక్రమః. అనుత్తమో దురాదర్శః కృతజ్ఞ కృతిరాత్మవాన్. సురేశ శరణం శర్మ విశ్వరేఖా ప్రజాభవః. అజం సంవత్సరో జాలః ప్రత్యయ సర్వదక్షిణః. సర్వేశ్వర సిద్ధ సర్వాదిరచ్యుతః. తృషా కపిలమేయాత్మా సర్వయోగవినిశ్రుతః. వసుమనాసస్య సమాతః సంహితః సమః. అమోఘః పుండరీకాక్షో వృషకర్మా వృషోదరః. రుద్రో బహుశిరా బభ్రుర్ విశ్వయోనిసృజిశ్రవాః. అమృతశాశ్వతస్థానుర్ వరారోహో మహాతపాః. సర్వదిగ్భానుర్ విశ్వక్సేనో జనార్దనః. వేదో వేదవిదవ్యంగో వేదాంగో వేదవిత్కవిః. లోకాదక్ష సురాదక్షో ధర్మాదక్ష కృతాకృతః. చతురాత్మా చతుర్వ్యూహశ్చతుర్ద్రశ్చ చతుర్భుజः. బ్రాజిష్ణుర్భోజనం భోక్తా సహిష్ణుర్జగదాదిజः. అనగో విజయో జేతా విశ్వయోనిసృజిశ్రవః. ఉపేంద్రో వామన ప్రాంశురమోఘశుచిరుచితః. అమితః సంగో ధృతాత్మా నియమో యమః. సదా యోగి వీరః మాధవో మధుః. యతీంద్రియో మహామాయో మహోత్సాహో మహాబలః. మహాబుద్ధిర్మహాసిద్ధ్యో
सुवर्णो भुजगोत्तमः हिरण्यनाभो सुतपा पद्मनाभ प्रजापतिः विवृतः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्वग्भि वाचस्पतिरुदारः अमृतनिद्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संप्रमर्दनः अज संवत्सरो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतसाधु जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टकृचिः सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषभो विष्णु वृषपर्वो वृषोदरः वर्धनो वर्धमानश्च विविधश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिबिविशिष्टप्रकाशः ओजस्तेजोदुदिधर प्रकाशात्मा प्रतापनः रुद्रपश्चाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतं सुभवो भानुः शशबिन्दुः औषधं जगतः सेतु सत्यधर्मपरायणः भूतभव्यभवन्नाथ पवनः पावनो नलः कामकृत्कान्तः कामी कामप्रदः प्रभुः युगादियुगावतो नैकमायो अदृश्योऽव्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः प्रथितः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवो पुरन्दरः अशोकस्तारणस्तारशूरश्चौरजनेश्वरः अनुकूलो शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्षः पद्मनाभशरीरभृत् महद्विरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाबायो वेगवानविताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो भुवः व्यवसायो व्यवस्थानः संस्थानस्थानदोद्भवः परदिं परमो स्पष्टसुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणः प्राणदः प्रणवप्रदुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरदोक्षजः सुदर्शनकालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारो प्रमाणं बीजमव्ययम् अर्थो नर्थो महाघोषो महाभोगो महाधनः मणिर्भिन्नः सविष्टो भूत् धर्मयूपो महामहः नक्षत्रनेमि
सूक्ष्म सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसदक्षरमक्षरम् अभिज्ञातो सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो बृहद्देवो देवेशो देवभृद्गुरुः वक्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो घृतपः सोमः पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्षस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दस् सत्यधर्मपरिक्रमः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्थिरसाध्यक्षो महाशृङ्गकृताकृत् महावराहो गोविन्दः सुशेषः कनकादली गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः अखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृव्यासो वाचस्पतिर्योधिजः सामगसाम निर्वाणं वेषजं विशद संन्यासकृच्छमशान्तो निष्ठाशान्तिपरायणम् शान्तिदष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वन्निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीमताम्बरः श्रीनिवासः श्रीविभावनः श्रीधर श्रेयस् श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्चानन्दो नन्दिज्योतिगणेश्वरः विदितात्मा विधेयात्मा सन्तीर्थिच्छिन्न संशयः उदीर्ण सर्वतचक्षुर्निशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अयुर्भोस्ततः प्रद्युम्नो मितविक्रमः शौरिशूरजनेश्वरः अनुकात्मा त्रिलोकेशः केशवः केशिहारिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म विवर्धनः ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाग्रहो महागर्तो महादेशो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सर्वस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्थितकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः
सर्वासु निलयो नरः दर्पदो धृतो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकः सबक्कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी शून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः पुरुषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्च चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः लोकसारङ्गस् सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः सुन्दो रत्ननाभो सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णवण्डुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः मुन्दरः कुन्दः पर्जन्यः पावनो निलः मृतांशोऽमृतवपुः सर्वज्ञो सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः यद्रोदोदुम्बरोऽश्वत्थः चाणूरान्ध्रनिषूदनः सहस्राक्षिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः बृहत्कृशस्थूलो गुणबृन्निर्गुणो महान् सुधृतस्वास्य प्राग्वंशो वंशवर्धनः परभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामस् सुपर्णो वायुवाहनः धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियालोहः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति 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 भू स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दशः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिनाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः दक्षिणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पृथुः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः
सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः नन्दनश्रेष्ठा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यस् सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वासुदेवोऽभिरक्षतु नमः इति క్షీరాబ్ది ద్వాదశిని పురస్కరించుకుని విష్ణు సహస్రనామ పారాయణ గావించినటువంటి గాయత్రి బృందానికి ధన్యవాదాలు తెలియజేసుకుంటున్నాం.